सभायै नमः। काव्यप्रकाशः मम्मटाचार्येण विरचितः। मम्मटः नाम सरस्वत्याः अवतारः। अलङ्कारशास्त्रे अत्युत्तमग्रन्थः काव्यप्रकाशः। प्रामाणिकं सरलञ्च। काव्यप्रकाशः प्रामाणिकग्रन्थः। तदा तस्य सारल्यं विद्यते, सरलतया वर्तते, काठिन्यं नास्ति तस्मिन् ग्रन्थे। अलङ्कारशास्त्रविषयाः सर्वे अस्मिन् ग्रन्थे प्रकाशिताः। 10 उल्लासाः सन्ति। प्रथम द्वितीय तृतीय MA कृते निर्धारितं वर्तते। First, second and third chapters are prescribed for MA final year first paper. मम्मटः टकारान्ताः सर्वे काश्मीरवासिनः। टा अर्थात काश्मीरवासी। Ending with ta means is definitely Kashmirian. Any ta ending with ta, any name you take, Kayyata, any ta ending with ta, automatically they are Kashmirians. Alankara Shastraha काश्मीरे एव जन्मलब्धः प्रसृतश्च। अभिनवगुप्तः तत्रस्थः एव। ध्वन्यालोककर्ता आनन्दवर्धनोऽपि काश्मीरवासी एव। सर्वे अलङ्कारशास्त्रग्रन्थकर्तारः सर्वेपि 99%, either maybe 1 or 2 may be exception, but 99% अलंकार शास्त्र प्रणेतारः काश्मीर देशवासिनः सर्वेपि काश्मीरे एव ते तत्र आसन्। काश्मीर शैवैजम् इति शैवे एका प्रधान शाखा वर्तते। काश्मीर शैवैजम् तदेव प्रत्यभिज्ञा इति कथ्यते। प्रत्यभिज्ञा प्रत्यभिज्ञा नाम अभिज्ञा ज्ञातम्, अभिज्ञान शाकुन्तलं तदेव प्रत्यभिज्ञा एव तत्र वर्तते। यदा शकुन्तला आगता दुष्यन्तं प्रति कथयति, अहं तव पत्नी गांधर्वेण विधिना त्वया अहं परिणीता। एकं पुत्रः अपि मम गर्भे वर्तते। नाटके गर्भे वर्तते, भारते तु बहिरेव वर्तते। पुत्रः उत्पन्नः इति भारते आदिपर्वणि वर्तते, किन्तु अभिज्ञानशाकुन्तले तु अपत्यं गर्भे वर्तते। यदा सा आगता तदा सः निराकरोत्। नाम तां न ज्ञातवान्। ततः सा गता, कुत्र गता न जाने। आकाशात् एकः ज्योतिः आगत्य शकुन्तलाम् उपरि नयति। सा ज्योतिः नाम
माता मेनका अप्सरसलोके वर्तते। सा ज्योतिरूपेण आगत्य शकुन्तलाम् उपरि नयति। तदनन्तरम् अङ्गुलीयकं लब्धं राज्ञा। तदा सः पश्चात्तापयुक्तः, अरे शकुन्तला मया परिणीता, पुत्रः अपि उत्पन्नः, तं नीत्वा आगता, यदा सा आगता मया निराकृता, तस्य अवमानः कृतः, मया प्रत्यभिज्ञातः, अभिज्ञातः, अभिज्ञानं न संजातं मया, किन्तु यदा अङ्गुलीयकं लब्धं तदा सा पश्चात्तप्त हृदयः, मया अपराधः कृतः। आगतां पत्नीं विवाह संस्कारेण परिणीतां पत्नीं ताम् अहं त्यक्तवान्। इदानीं कुत्र वर्तते? कुत्र वर्तते? ज्योतिः आगत्य आकाशं नीतवान्। कुत्र लब्धुं शक्यते वा? इति पश्चात्तापः। एतदेव प्रत्यभिज्ञा। यदा देवः अस्माकं सकाशे आगमिष्यति, गच्छ गच्छ, मम समयः नास्ति, किं कर्म नास्ति वा, भिक्षुकरूपेण किमर्थं मां इति आगतं देवं वयं निराकुर्मः। यदा ज्ञायते स एव भगवान् अस्माकम् उद्धरणाय भिक्षुकरूपेण आगतः इति ज्ञायते, तदा पश्चात्तापः जयति। तदेव प्रत्यभिज्ञा। आगतं त्यक्त्वा गमनानन्तरं पश्चात्तापः। लाभः कः? చేతులు గాలినాక ఏం లాభం చెప్పండి? మీరు ఆకులు పట్టుకుంటే ఏం లాభం? చేతులు గాలినాక అదేదో మొదలు పట్టుకుంటే ఆకులతో కొంచెం చేతులు కాక కదా, తదా కర్తుం శక్యతే కిల. యదా భగవాన్ ఆగతః భిక్షుక రూపేణ తం నిరాదరేణ అవమాననం కృత్వా ప్రేషయామః, तदनन्तरं स एव देवः इति ज्ञात्वा पश्चात्तापम् अनुभवामः। यदा राजा दुष्यन्तः आगतां पत्नीं मेनका विश्वामित्रयोः सुतां पद्मिनी लक्षण संयुक्तां पुत्रं दातुम् आगतां गर्भवतीं निरादरेण अहं त्यक्तवान् इति पश्चात्तापम् अनुभवति। कुत्र सा लभ्यते इति प्रयत्नः क्रियते। तदैव अस्माभिरपि तदैव क्रियते। दर्शनं दातुं भगवान् अस्माकं गृहम् आगतवान्। आगतं तं भिक्षुका गच्छ गच्छ इति निराकरणं कृत्वा पुनः तस्य दर्शनार्थं प्रयत्नं। लाभः कः? एतदेव प्रत्यभिज्ञा। एतत् काश्मीर शैवइजम् इति शैव मते संप्रदाये तस्य प्रत्यभिज्ञा इति अन्यदेव तत् शाखा वर्तते। भगवन्तं अतः यः कोऽपि आगमिष्यति चेत् अनादरः न कर्तव्यः। येन रूपेण देवः आगमिष्यति न जानीमः। अस्मान् उद्धर्तुम्, अस्माकं दर्शनं दातुम्, अस्माकं पापान् निराकर्तुं भगवान् आगतः गृहं प्रति। तम् अवमानं कुर्मः, निरादरणं कुर्मः, निराकरणं कुर्मः। प्रत्यभिज्ञा इति अलङ्कारशास्त्रे ग्रन्थेषु सर्वत्रापि तत्र तत्र किमर्थमित्युक्ते सर्वेपि काश्मीरीयाः। इदानीं काश्मीरम् अन्यत् वर्तते। डॉक्टर्स
किन्तु तान् वयं पृच्छभि न जानीमः, पृच्छभिः तत्र वर्तते, ते डाक्टर्स् इति चिन्तयामः वयं, किन्तु डाक्टर्स् प्राणरक्षकाः न प्राणभक्षकाः इति सत्यं सत्यं सञ्जातम्। हैदराबादीयः एकः डाक्टर् वर्तते, सः विषं कथं निर्माणं कर्तव्यं तदपि एरण्ड बीजेभ्यः, कास्टर आइल शरीरस्य कृते महदुपकाराय भवति। कास्टर आइल मलबद्धं निवारयति, शीतं प्रदाययति। तत्र एरण्डे फले सर्वे गुणाः एव सन्ति, किन्तु अस्माकं डॉक्टर तत्र विषः किं वर्तते इति तत् विषं निर्माणं कृतवान् एरण्डफलेभ्यः एव, एरण्डबीजेभ्यः एव। सत्यं भवतु नाम, किन्तु काव्यप्रकाशः प्रथमं मंगलाचरेण आरभ्यते। तेन किं मंगलाचरणं वर्तते? तत्र किं वर्तते? ब्रह्मसृष्टिः वर्तते, कविब्रह्मसृष्टिः वर्तते। द्वावपि ब्रह्माणमेव, एकः चतुर्मुखब्रह्म, अन्यः कविब्रह्म। सः अपि सृष्टिं करोति, एषः अपि सृष्टिं करोति। ब्रह्मापि सृष्टिं करोति, कविब्रह्मापि सृष्टिं करोति। कस्य सृष्टिः समीचीना वर्तते इति अस्माभिः तत्र परीक्षा कर्तव्या। ब्रह्मणः सृष्टिः समीचीना वर्तते वा, कविब्रह्मणः सृष्टिः समीचीना वर्तते वा? ब्रह्मसृष्टौ सुखं वर्तते, दुःखं वर्तते, सत्यं किल? वयं सर्वेपि तत्र ब्रह्मसृष्टावेव स्मः, वयं जानीमः। उपरि सुखमिव दृश्यते, किन्तु अन्ततः दुःखमेव वर्तते। कविसृष्टिस्तु दुःखलेशः अपि नास्ति, दुःखस्पर्शः एव नास्ति, सुखं सुखं सुखं। ब्रह्मसृष्टौ नियति नियमाः सन्ति। यदि ब्रह्मा एकं धनवन्तं स्रष्टुमिच्छति चेत् तस्य कर्म दृष्ट्वा, प्रारब्धं संचितं कर्म दृष्ट्वा, यदि तेन पुण्यं क्रियते चेदेव तं धनवान् रूपेण स्रष्टुं शक्यते। यदि पापं कृतं तं धनवन्तं कर्तुं तत्र चतुर्मुख ब्रह्मा समर्थो न भवति। नियतिकृत नियम सहितः तत्र सः, सा सृष्टिः नियतिकृत नियम सहिता। किन्तु कवि सृष्टिः तत्र नियतिकृत नियमाः एव नास्ति। यदा इच्छसि तदा कर्तुं शक्यते। धनवन्तं दरिद्रं कर्तुं शक्यते, दरिद्रं धनवन्तं कर्तुं शक्यते। यत्किमपि वा लेखनीं नीत्वा सः लिखति, तदेव सत्यं भवति। नियतिकृत नियमरहिता कविसृष्टिः। नियतिकृत नियमरहितां ह्लादैकमयीं चतुर्मुखसृष्टौ आह्लादः किंचित् वर्तते, दुःखमधिकं वर्तते। किन्तु कविसृष्टौ केवलम् आनन्दम् आनन्दम् आनन्दं, दुःखमेव नास्ति, दुःखस्पर्शः एव नास्ति। करुणरसेपि आनन्दः भवति, दुःखं न भवति। लोके यत् सुखमिव दृश्यते तत्र दुःखं वर्तते। पैन पटारं लोन लोटारं वर्तते, किन्तु कविसृष्टौ तदा नास्ति। आनन्दम् आनन्दम् आनन्दम्। अनन्यपरतन्त्रां ब्रह्मसृष्टिः वर्तते,
सः परतन्त्रः। त्रिमूर्तयः यद्यपि एकः सृष्टिं करोति, एकः रक्षणं करोति, अन्यः लयं करोति, किन्तु ते अपि परतन्त्राः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, किन्तु त्रिमूर्तिभ्यः अन्यत् परं ब्रह्म वर्तते। तत् परे ब्रह्मणि अधीनाः एते त्रयः। कविः यद्यपि ब्रह्मा सृष्टिं करोति, सः ब्रह्मा स्वतन्त्रः नास्ति, परतन्त्रः, अन्यपरतन्त्रः। किन्तु कविः, अस्माकं कवि ब्रह्म स्वतन्त्रः। तस्य यत्किमपि कर्तुं शक्यते, कोऽपि न पृच्छति किमर्थम् एवं कृतमिति। कविं यः कोऽपि न पृच्छति, अतः स्वतन्त्रः। नियतिकृत नियमरहितां ह्लादैकमयीम् अनन्य परतन्त्रां नवरसरुचिरां। ब्रह्म सृष्ट्यौ कति रसाः सन्ति? ब्रह्म सृष्टौ चतुर्मुख ब्रह्मणा यत् सृष्टम् अस्मिन् संसारे कति रसाः सन्ति? रसालెన్ని? తినే పదార్థాలు తత్ మధుర ఆమ్ల లవణ కటు కషాయ తిక్త షడ్రసాः एव सन्ति। किन्तु कविसृष्टौ कति रसाः सन्ति? नवरसाः, नवरसरुचिराम्। अत्र षड्रसाः, तत्र नवरसाः। नवशब्दस्यापि नवसङ्ख्यार्थः नूतन नूतन रसाः, नवनवीन रसाः। भक्तिरसः वर्तते, वात्सल्यरसः वर्तते, बहवः नवनव रसाः तत्र आगमिष्यन्ति, वर्तन्ते तत्र। किन्तु अत्र तु केवलं षड्रसाः पुरातनाः एव। ततः अन्यत् किमपि आविष्करणं न क्रियते, न क्रियते च, न सम्भवति च। किन्तु कविसृष्टौ नवरसरुचिराम् आदधति भारती कविर्जयति। ब्रह्मणः भारती वर्तते एषा सरस्वती, चतुर्मुख ब्रह्मणः पत्नी। कवेः सरस्वती अन्या वर्तते, सा एतस्याः अपि अधिकं शोभते। सरस्वती सा वास्तविकतया, एषा केवलं चतुर्मुख ब्रह्मणः पत्नी, किन्तु सा तु कविब्रह्मणः सरस्वती वर्तते। सा जगति राराजते इति मङ्गलश्लोकः। एतत् अलङ्कारशास्त्रग्रन्थं, तदेव तत्र व्याख्याने लिखितम्। आनन्दवर्धनेन श्लोकारिकाः लिखिताः। शास्त्रग्रन्थे श्लोकान् कारिकापदेन व्यवहारः कर्तव्यः। काव्ये नाटके श्लोकाः इति वक्तव्यं, शास्त्रग्रन्थेषु कारिकाः कारिकाः। तस्य व्याख्यानमपि तेन संस्कृतभाषायामेव सरलं व्याख्यानमपि, वृत्तिः इति कथ्यते, सापि तत्र लिखितं वर्तते। तेन निरूप्यते ब्रह्मसृष्टेः कविसृष्टिः महीयसी इति। एषः एतत् अलङ्कारशास्त्रग्रन्थः। अलङ्कारशास्त्रं नाम शास्त्राणि वर्तन्ते, तर्कशास्त्रं, व्याकरणशास्त्रं, मीमांसाशास्त्रं, वेदान्तशास्त्रम्। एवं रूपेण एतदपि अलङ्कारमपि शास्त्रं वर्तते, अलङ्कारशास्त्रम्। एतदपि सप्तमं वेदाङ्गं। यदा षड् वेदाङ्गानि सन्ति, शिक्षा, व्याकरणं, कल्पः, छन्दः, ज्योतिषं निरुक्तं, तथैव अलङ्कारशास्त्रमपि सप्तमं वेदाङ्गः। तत्र काव्यं किमर्थं पठनीयम् इति प्रश्नः। प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते इति न्यायः।
अतः काव्यं किमर्थं पठनीयं तत्र काव्यप्रयोजनानि प्रथमं कथयति। काव्यं यशसे अर्थकृते व्यवहारविदे शिवेतरक्षतये सज्जः परनिर्वृतये कान्तासम्मिततया उपदेशयुजे। काव्यं यशसे कविताकरणेन किं प्रयोजनं? कीर्तिः भवति। वाल्मीकिः कदा अभवत्, व्यासः कदा अभवत्, कालिदासः कदा आसीत्, किन्तु इदानीमपि ते कीर्तिकायेन विराजन्ते। जयन्ति ते सुकृतिनः रससिद्धाः कवीश्वराः नास्ति तेषां यशः काये जरामरणजं भयम्। अतः काव्यं काव्यकरणेन काव्यलेखनेन किं प्रयोजनं नाम काव्यं यशसे काव्यकरणेन कीर्तिः फेम गुड नेम। वाल्मीकिम् अद्यापि स्मरामः, कालिदासम् अद्यापि स्मरामः। काव्यं यशसे। द्वितीयम् अर्थकृते धनमपि आगमिष्यति। किमर्थमित्येत् जीवनाय धनम् आवश्यकं वर्तते। लक्ष्मी सरस्वत्याः अनुग्रहः तदैव लक्ष्म्याः अनुग्रहोऽपि अपेक्षितः। काव्यकरणेन कवितालेखनेन किं भवति नाम अर्थकृते अर्थं लभ्यते, धनं लभ्यते, धनं लभ्यते। दरिद्रोऽपि कविः काव्यं कृत्वा धनी भवति। तत्र उदाहरणं तेनैव दत्तम्। एकः धावकः नाम निर्धनः कविः आसीत्। तेन 3 नाटकानि लिखित्वा काव्यप्रकाशकर्ता मम्मटः एव उदाहरति। 3 नाटकानि विलिख्य श्रीहर्षराज्ञे दत्त्वा अधिकं धनं प्राप्तवान्। तदनन्तरं श्रीहर्षः स्वकीयनाम्ना तानि नाटकानि प्रकाशितवान्। नागानन्दं, प्रियदर्शिका, रत्नावली। गोस् टू रैटर्स् इति वर्तन्ते, पदम् उपयुज्यते गोस् टू रैटर्स् इति। अन्येन लिख्यते, स्वस्य नाम्ना प्रकाशं कुर्वन्ति, किन्तु धनं तु तस्य लब्धम्। अतः काव्यकरणेन धनप्राप्तिः भवति। व्यवहारविदे व्यवहारज्ञानं नाम पितुः सकाशे कथं वर्तितव्यं, गुरोः सकाशे कथं वर्तितव्यं, मित्रसकाशे कथं वर्तितव्यम् इत्यादि ज्ञानं रामायणादि महाकाव्य पठनेन सकृदनायां जायते। रामः पितृवाक्य परिपालनाय राज्यमपि तृणमिव त्यक्त्वा 14 वर्षम् अरण्यानि गतवान्। अतः अस्माभिरपि पितुराज्ञा परिपालनीया इति व्यवहारज्ञानम् एतेन भवति। शिवेतरक्षतये अमङ्गलनाशश्च काव्यात् भवति। यदा धैर्यं नास्ति, मानसिक दुर्बलता भवति चेत्, यदि हनुमान चालीसा पठ्यते चेत् बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। हनुमान चालीसा पठनेन अथवा सुंदरकांड, रामायण सुंदरकांड पठनेन निर्भयत्वं, शिवेतरक्षतैः अमङ्गलनाशः अपि भवति। तत्र उदाहरणं मम्मटेन दत्तं। मयूरो नाम कविः कुष्ठरोगपीडितः सूर्यशतकं विलिख्य
कुष्ठरोगात् मुक्तः सञ्जातः। आरोग्यं भास्करादिच्छेत् इति खलु। अतः आरोग्यप्रदातारं सूर्यं स्तुत्वा कुष्ठरोगात् विमुक्तः सञ्जातः। अतः काव्यात् अमङ्गलनाशः शिवेतरक्षतिः। शिवं अर्थात् मंगलम, शिवेतरम मीन्स अमंगलम, अशुभम, तस्य नाशः काव्येनैव भवति। सद्यः परनिर्वृतये अत्रैव भवन्ति। यदा रामायणं नीतमस्ते तत् पठित्वा तस्मिन् निमग्नो भूत्वा सर्वं विस्मरति, केवलं स्वयमेव रामः इति मत्वा आनन्दम् अनुभवति। सज्जः परनिर्वृतये, सज्जः तत्क्षणमेव परानन्दः, ब्रह्मानंद सहोदरः आनन्दः केवलं नाटकदर्शनेन अथवा काव्यपठनेन, दृश्यकाव्यं चेत् तस्य दर्शनेन, श्रव्यकाव्यं चेत् तस्य अध्ययनेन सज्जः परनिर्वृत्तिः। लौकिकानंद नास्ति, एतत् परनिर्वृत्तिः अलौकिकानन्दः, ब्रह्मानंद सहोदरः, तादृश आनन्दः काव्यपठनात् भवति। कान्तासम्मिततया उपदेशयुजे, कविता केवल मनोरंजन मात्र नहीं, उपदेशात्मकता होना चाहिए। तुलसीदासः सर्वदा कथयति, केवल मनोरंजन के लिए एक नाटक मंचन या अथवा काव्य लेखन नहीं है, उससे कुछ उपदेश सीखने को मिलना चाहिए। जैसा सच्चा हरिश्चंद्र नाटक देखने के बाद फिर भी झूठ बोले तो सच्चा हरिश्चंद्र नाटक का क्या लाभ है? उससे उपदेश सीखो। सच्चा हरिश्चंद्र नाटक का एक बार देखने के बाद परिवर्तन होना चाहिए, वो उपदेशात्मकता रहती है। रामायण पढ़ने के बाद माता पितरं प्रति अनादरः कदापि न भवति, उपदेशात्मकता वर्तते। भार्या भर्तृ संबंधः, सीता रामम् अनुसृत्य 14 वर्षं यावत् अरण्यं गता इति तादृश उपदेशात्मकता वर्तते। अतः काव्यम् उपदेशं प्रददाति, तदपि सरलतया सरसतया हृदयंगमरीत्या, न तो कठिनतया। सर्वेपि उपदेशं ददन्ति, वेदः उपदेशं ददति, पुराणानि अपि उपदेशं ददन्ति। वेदः राजा इव कठिनतया आज्ञापयति, सत्यं वद, धर्मं चर, मातृदेवो भव, पितृदेवो भव, नो चेत् नरके पातयामि इति राज प्रभुवत् राजवत् उपदेशं ददाति वेदः। पुराणानि मित्रतया उपदेशं ददन्ति, किन्तु काव्यन्तु कान्तासम्मिततया उपदेशयुजे। कान्तासम्मिततया, यदा रमणी भर्तारं मनोरंजकरीत्या उपदेशं ददाति, किन्तु मनोरंजकरीत्या, हृदयरंजकरीत्या, तदा काव्यमपि तादृश उपदेशं प्रददाति इति। काव्यप्रयोजनानि काव्यं यशसे, अर्थकृते, व्यवहारविदे, शिवेतरक्षतये, सज्जः परनिर्वृतये, कान्तासम्मिततया उपदेशयुजे इति षट् प्रयोजनानि तत्र काव्यप्रयोजनम् इति द्वितीयम्। तदा चेत् तत्र प्रश्नः भवति,
तादृशम् उत्तमं काव्यं किल, सर्वम् उत्तमं वर्तते। किमर्थं सर्वे कवयः न भवन्ति? यूयं किमर्थं कवयः न भवन्ति? अहं किमर्थं कविः न भवामि? सर्वैः कविभिः भवितव्यं किल। यदि उत्तमः सः काव्यं भवति चेत् सर्वेपि काव्यानि रचयेयुः। नाम सर्वे कर्तुं सामर्थ्यं नास्ति, सर्वे कवयः न भवन्ति। केचन एव द्वित्राः पञ्चशो वा महाकवयः इति गण्यन्ते इति ध्वन्यालोके कथयति। केवलं द्वौ अथवा त्रयः अथवा पञ्च अथवा षट्, अन्ये केवलम् उपाधिमात्रेण कवयः, वास्तविकतया ते कवयः नास्ति इति ध्वन्यालोके आनन्दवर्धनः कथयति। द्वित्राः नाम द्वौ नाम सूर्यसदृशः चन्द्रसदृशः। कः? व्यासः सूर्यः, वाल्मीकिः चन्द्रः। द्वौ नाम तौ द्वावेव। अथवा तृतीयः नाम कालिदासः, कालिदासः। अथवा पञ्च नाम अन्यौ द्वावपि, भारवी माघः, पञ्च। अथवा लास्ट षट् श्रीहर्षः। अन्ये सर्वे नाममात्र नामधारी कवयः, केवलं पञ्चशो वा द्वित्राः पञ्चशो वा इति ते कथयति। किमर्थम् अस्माभिः वाल्मीकि सदृशैः न भविष्यामः? तत्र कारणं किम्? वयं सर्वे कवयः किमर्थं न भवामः इति चेत् तत्र मम्मटः कथयति, शक्तिः, निपुणता, लोकशास्त्रकाव्याज्यवेक्षणात्, काव्यज्ञशिक्षया अभ्यासः इति हेतुः तदुद्भवे। कविना भवितव्यम् इति चेत् तत्र प्रथमं शक्तिः अपेक्षते, प्रतिभा, शक्तिः, टैलेंट, टैलेंट तत् जन्मतः एव आगमिष्यति केषाञ्चन कृते। टैलेंट वर्तते, प्रतिभा। द्वितीयं व्युत्पत्तिः। व्युत्पत्तिः नाम बहुग्रन्थपठनात् ज्ञानम् आगमिष्यति। व्याकरणं, तर्कं, मीमांसा सर्वेषां शास्त्रग्रन्थानां पठनेन व्युत्पत्तिः, ज्ञानम् आगमिष्यति। ज्ञानं व्युत्पत्तिः। मम्मटः कथयति, शक्तिः निपुणता इति कथयति। व्युत्पत्तिमेव नैपुण्यं, स्किल्स। नैपुण्यं कथं भवति इति चेत् लोकशास्त्रकाव्याज्यवेक्षणात्, लोकावेक्षणात्, शास्त्रावेक्षणात्, काव्यावेक्षणात्। Observation of the world, studying of the sciences, studying of the poems. काव्य शास्त्र अध्ययनेन व्युत्पत्तिः भवति। प्रतिभा प्रथमं, द्वितीयं व्युत्पत्तिः। व्युत्पत्तिः यदि द्वावेव अलं नास्ति, अभ्यासः करणीयः। प्रत्यहमपि श्वेतपत्राणि नीत्वा कृष्णपत्राणि करणीयं। तत्र अक्षराणि लेखनीयं तस्य। प्रथमपर्यायः, द्वितीयपर्यायः, प्रथममासं, द्वितीयमासं, प्रथमवर्षं, द्वितीयवर्षं, बहु प्रयत्नकरणेन साधनमुन पनुलु समकूरु धरलोन। अभ्यासः, रेग्युलर प्रैक्टिस, not leaving till the getting the talent. Efforts, you put the maximum efforts.
प्रयत्नः करणीयः, अभ्यासः अभ्यासः। प्राक्टिस् मेक्स् ए मैन परफेक्ट। प्राक्टिस् करणीयं। प्रथमं प्रतिभा आवश्यकी, टैलेंट। सेकंड इज व्युत्पत्तिः। By the reading of the many books you will get that knowledge, व्युत्पत्ति। तृतीयं practice। कदा practice करणीयमिति चेत् वामनः काव्यालङ्कारसूत्रे कथयति कदा practice करणीयम्। अस्माभिः कदा उत्थीयते शय्यातः? 9 वादने उत्थानं कर्तव्यं वा? वामनः कथयति ब्राह्मी मुहूर्ते उत्थातव्यं। तदा प्रकृतिः निश्शब्दं वर्तते। पक्षीणां किलकिल रावाः, सूर्यस्य उदयः अरुणोदयः, ऋषिभिः तत्र तत्र वेदमन्त्र पठनं। तस्मिन् काले यदि भवता प्राक्टिस् क्रियते काव्यलेखने इति ब्राह्मी मुहूर्ते लेखनीयम् इति कथयति। तदा उत्थाय एवं रीत्या यदि प्रत्यहं प्रयत्नं क्रियते चेत् one day not one day you will become a great poet. It is our efforts, that's all. If you put the maximum efforts, definitely you will reach that level. अतः शक्तिः, निपुणता, नैपुण्यं, skills. How that comes means lokashastra kavyadi avekshanat. Observance of the world, studying of the works, shastra granthas. Kavyajna sikshaya abhyasa. You make practice. First you go to Kavyajna, one who is expert in writing the poem. You go there. You take the guidance from him. Kavyajna shiksha. Don't make only self-practice. You take the guidance of the teacher. He will guide you. Yadi trayaha bhavati chet tada saha kavita saraswati avasyam agamishyati. किंतु सरस्वत्याः आगमनाय प्रतिभा अपेक्षते, व्युत्पत्तिः अपेक्षते, अभ्यासः अपेक्षते। एतत् त्रयं मिलित्वा एव हेतुः। केवलं प्रतिभा भवति चेत् महाकविः न भवति, केवलं व्युत्पत्तिः न, केवलम् अभ्यासः। प्रतिभा व्युत्पत्ति अभ्यास त्रयं मिलित्वा शक्तिः, निपुणता, लोकशास्त्र काव्याज्यवेक्षणात् काव्यज्ञ शिक्षया अभ्यासः इति हेतुः तदुद्भवे। महाकाव्य उद्भवे त्रयं मिलित्वा कारणं भवति। त्रयं मिलित्वा कारणानि न, त्रयं मिलित्वा एकमेव कारणम्। यदि त्रिश्रुषु एकमपि नास्ति चेत् कविता न गमिष्यति इति काव्यकारणानि एतत्। तदनन्तरं काव्यं नाम किं, कीदृशं तस्य स्वरूपं, वाट् इस् द डेफिनेशन् आफ् द पोयम्। तदा सः कथयति तत् अदोषौ शब्दार्थौ सगुणौ अनलंकृति पुनः क्वापि। काव्यं नाम शब्दार्थौ, शब्दः भवेत्, अर्थः अपि भवेत्। These two are main from appearing from the outside also. If they are two, that itself a body of the poem. शब्दार्थौ शरीरं। यदा अन्यान् वयं पश्यामः, किं पश्यामः? तस्य शरीरं पश्यामः, तस्य आत्मानं पश्यामः वा? न, तस्य मनः न पश्यामः। तदैव काव्यं नाम शब्दार्थौ। शब्दः वर्तते,
शब्दस्य अर्थः वर्तते। अतः शब्दार्थौ कीदृशौ शब्दार्थौ मीन् नाम अदोषौ दोषरहितौ शब्दः वर्तते अर्थः वर्तते किन्तु दोषः भवति चेत् तत् काव्यं न भवति। अदोषौ दोषरहितौ सगुणौ तत्र गुणैः भवितव्यं। गुणाः नाम यदा मानवस्य कृतेपि गुणाः अपेक्षिताः। नोबल क्वालिटीस् दया अहिंसा सत्यम अस्तेयम अपरिग्रह एवं सद्गुणाः सन्ति किल। यदा मानवे सद्गुणाः अपेक्षन्ते तदैव काव्येपि गुणाः सन्ति। श्लेषः प्रसादः दशगुणाः इति तैरुक्तं, केचन त्रयः एव गुणाः इति। ओजः प्रसादः तृतीयं माधुर्यम् इति त्रयः गुणाः अपेक्षिताः। ओजः नाम पवर्फुल डेलिवरी, प्रसादः नाम प्लेजेंट, माधुर्यं मीन्स स्वीट। अतः एतादृश गुणत्रयं तत्र भवेत्। प्रथमं दोषराहित्यं, तदनन्तरं गुणसहितत्वं, तदनन्तरम् अलङ्काराः अपि भवेयुः तत्र। यदा मानवेपि अलङ्काराः भवन्ति चेत् सः धनी उत्तमः इति तत्र गौरवं सर्वे गुणाः काञ्चनमाश्रयन्ति इति। वस्त्रेण वपुषा वाचा विजया विनयेन च इति। प्रथमं भूषणानि दृष्ट्वैव तस्य गौरवं दीयते। तथैव काव्येपि अलङ्कारैः भवितव्यं। शब्दालङ्काराः भवेयुः, अर्थालङ्काराः भवेयुः। यत्र कुत्रापि नास्ति चेत् अपि चिन्ता नास्ति। नाम अवश्यं भवेयुः इति न, गुणाः अवश्यं भवेयुः, दोषाः अवश्यं न भवेयुः, अलङ्काराः अपि तत्र तत्र भवेयुः न भवेयुः, तत्र चिन्ता नास्ति इति काव्यलक्षणम्। अदोषौ शब्दार्थौ सगुणौ अनलङ्कृति पुनः क्वापि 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 अलङ्काररहितावपि चिन्ता नास्ति। सर्वत्र स्फुटालङ्काराः अस्फुट अलङ्कारैः भवितव्यम्। अलङ्काराः सन्ति चेत् मानवस्य शोभा भवति। तथैव काव्यस्यापि अलङ्काराः भवन्ति चेत् शोभा भवति। यदि न भवन्ति चेत् चिन्ता मास्तु, तदपि काव्यं भवति इति काव्यलक्षणम् उक्तम्। तत्र उदाहरणमपि दत्तं, यः कौमारहरः इति। तत्र नायिका नायिकयोः शृङ्गाररसः तत्र वर्णितः। तत्र दोषाः न सन्ति, माधुर्यगुणः वर्तते, अलङ्कारः स्फुटतया नास्ति। भवतु, चिन्ता नास्ति। अलङ्कारः न भवति चेदपि तदपि उत्तमं काव्यमेव इति अङ्गीकृतमिति। तस्य कृते यः कौमारहरः इति उदाहरणं दत्तं। नाम काव्यं कतिविधम् इति प्रश्नः। काव्यभेदाः तत्र त्रयो भेदाः भवन्ति। उत्तमं काव्यं, मध्यमं काव्यं, अधमं काव्यं। नाम उत्तमं काव्यं नाम इदम् उत्तमम् अतिशायिनी व्यङ्गे वाच्यात् ध्वनिः बुधैः कथितः। यत्र ध्वनिः वाच्यार्थादपि, वाच्यार्थः वर्तते, ध्वनिः वर्तते, किन्तु वाच्यार्थादपि ध्वनेः प्राधान्यं भवति। ध्वनिः रमणीयतया भवति, ध्वनिः सुन्दरतया भवति।
तदा उत्तमं काव्यं भवति। इदम् उत्तमम् अतिशायिनि व्यङ्ग्ये वाच्यात् वाच्यार्थादपि अतिशयितः ध्वनिः ध्वनेः प्राधान्यं भवति चेत् तत् उत्तमं काव्यमिति कथयन्ति। कैः कथ्यते? बुधैः, पंडितैः। पंडिताः नाम के? तदपि वक्तव्यं किल। बुधैः इति कथितं। बुधाः नाम के? बुधैः वैयाकरणैः। सर्वेषां शास्त्राणां मूर्धन्यभूतं शास्त्रं शब्दशास्त्रं, शब्दब्रह्म निरूपकं शास्त्रं, स्फोट निरूपकं शास्त्रं व्याकरणशास्त्रं। सर्वैः वैयाकरणैरपि उच्यते स्फोट इति, तदेव अस्माभिः उच्यते ध्वनिः इति। अतः ध्वनिः यत्र प्रधानतया भवति तत् उत्तमं काव्यं भवति इति उत्तमकाव्यस्य लक्षणम् उक्त्वा तस्य उदाहरणम् एकं दत्तं वर्तते। सर्वेषु अलङ्कारशास्त्रग्रन्थेषु एषः एव उत्तमकाव्य उदाहरणतया दीयते। सर्वेषु अलङ्कारशास्त्रग्रन्थेषु काव्यप्रकाशो वा भवतु, ध्वन्यालोको वा भवतु, रसगङ्गाधरो वा भवतु, साहित्यदर्पणं वा भवतु, प्रतापरुद्रीयं वा भवतु, एतत् श्लोकमेव एतमेव उदाहरणं ते ददन्ति इति। निःशेषच्युतचन्दनमिति श्लोकं तत्र नाम तत्र वाच्यार्थः वर्तते। नाम वाच्यार्थः तत्र किं भवति इति चेत् नायिका दासीं प्रति वदति, हे दासी, मया त्वां मम भर्तुः सकाशे गत्वा मम वेदनां, मम बाधां, मम वियोगावस्थां तस्मै उक्त्वा तम् अत्र आनय इति मया प्रेषितम्। तत् त्वया आचरितम् इति वाच्यार्थः। किन्तु व्यङ्ग्यार्थः वर्तते, मया उक्तं तस्य सकाशे गत्वा मम बाधां भुक्त्वा तं नीत्वा आगच्छ इति गच्छते चेत् त्वं तत्र गत्वा तेन साकं रमितवती इति ध्वनिः वर्तते। अत्र वाच्यार्थः वर्तते, ध्वनिः वर्तते, ध्वनेः प्राधान्यं वर्तते। अतः एतद् उत्तमकाव्यमिति सर्वेषु अलङ्कारशास्त्रग्रन्थेषु एतदेव श्लोकम्। एका विज्जिका इति कवयित्री वर्तते, विज्जिका, तया लिखितम् एतत् श्लोकम्। स्त्री कविः, सा लिखितवती, सा तां तस्याः कविता। सा उक्तवती वास्तविकतया अहमेव सरस्वती, सा सरस्वती न भवति। सर्वे कथयन्ति शुक्लवर्णा सरस्वती इति, वृथैव दण्डिना प्रोक्ता सर्वशुक्ला सरस्वती, सा कथयति, विज्जिका कथयति। दण्डी महोदयेन लिखितं सर्वशुक्ला सरस्वती इति, वृथैव दण्डिना प्रोक्ता सर्वशुक्ला सरस्वती, विज्जिकां माम् अजानता, अहमेव सरस्वती, श्यामा अहम् इति तया उक्तं श्लोकमेव सर्वेषु अलङ्कार नाम तादृशं महत् श्लोकम्। सर्वेषां महाकवीनां काव्यानि एकत्र, एतत् श्लोकम् एकत्र स्थाप्यते चेदपि एतत् तादृशं मनोहरं मनोरञ्जकं ध्वनियुक्तं महाकाव्यमिति। अतः एतद् उत्तमं काव्यमिति सर्वैः अलङ्कारिकैः सर्वेषु अलङ्कारशास्त्रग्रन्थेषु एतदेव उदाहरणं दत्तं वर्तते। द्वितीयं भवति मध्यमकाव्यम्। एतद् उत्तमकाव्यं। द्वितीयं भवति मध्यमकाव्यम्।
अतादृशि गुणीभूत व्यंग्यम व्यंग्ये तु मध्यमम्। द्वितीयं किमिति चेत् गुणीभूत व्यंग्यम। तत्रापि वाच्यार्थः आसीत्, ध्वनिः आसीत् उत्तमकाव्ये, किन्तु ध्वनेः प्राधान्यं तत्र वर्तते। किन्तु अस्मिंस्तु गुणीभूत व्यंग्ये अत्रापि ध्वनिः भवति, वाच्यार्थः भवति, किन्तु ध्वनिः प्रधानं न भवति, वाच्यार्थः प्रधानः भवति। ध्वनिः प्रधानं भवति चेत् उत्तमकाव्यं भवति। निःशेषच्युतचन्दनम् इति उदाहरणं। किन्तु यत्र ध्वनेः अप्राधान्यं, वाच्यार्थस्य प्राधान्यं, तत् गुणीभूतव्यङ्ग्यं भवति इति तत्र उदाहरणमपि दत्तं वर्तते। ग्रामतरुणं तरुण्या नवमञ्जुलमञ्जरी सनाथकरं पश्यञ्चा भवति मुहुर्नितरां मलिना मुखच्छाया। एकः युवकः स्वप्रेमिकायै सङ्केतस्थानं दत्तवान्। सायङ्काले तत्र नदीतीरे भवत्या आगन्तव्यमिति सङ्केतरूपेण सः उक्तवान्। एषा तत्र गतवती, प्रतीक्षां कृतवती। युवकः तत्र गतवान्, बहुकालं प्रतीक्षितवान्, नायिका तत्र नागता। ग्रामतरुणं युवकं तरुण्या नायिकया नवमञ्जुलमञ्जरी सनाथकरं, तस्य हस्ते नव नूतनं फ्रेश मञ्जरी सनाथकरं, पुष्पमञ्जरी युक्तं शाखा वर्तते। तं दृष्ट्वा अस्याः मुखच्छाया मलिना सञ्जाता इति तत्र वाच्यार्थः। व्यङ्ग्यार्थः किमिति चेत् त्वदर्थम् अहं तत्र गतवान्, त्वं न गतवती इति व्यङ्ग्यार्थः। किन्तु वाच्यार्थः हस्ते नवमञ्जुलसनाथकरं दृष्ट्वा, नाम अयं गत्वा प्रतीक्षां कृत्वा तस्य साक्षीभूततया तत्र लतायाः शाखां नीत्वा आगतवान्। पश्यति, अहं गतवान् तत्र एकघण्टापर्यन्तमपि तव कृते प्रतीक्षां कृतवान्, त्वं नागतवती इति वाच्यार्थस्य ध्वनिः सहायतया वर्तते। अतः एतत् गुणीभूतव्यङ्ग्यं। नाम यदा सेवकस्य विवाहः सञ्जातः दासस्य, यदि विवाहार्थं राजा गच्छति चेत् तत्र प्राधान्यं कुत्र भवति? राज्ञः भवति वा, वरस्य भवति वा? कल्याणमण्डपे कः भवति? राजा भवति वा, वरो भवति वा? वरस्य प्राधान्यं वा, राज्ञः प्राधान्यं वा? तदुच्यताम्। वरस्यैव। किमर्थमिति चेत् एक दिन का सुल्तान, तस्मिन् दिने राजा तु स एव वरः। देवः आगमिष्यति चेदपि अप्रधानः भवति। तथैव अस्मिन् काव्ये वाच्यार्थस्य प्राधान्यं वर्तते, ध्वनेः अप्राधान्यं वर्तते। यद्यपि ध्वनिः राजसदृशः प्रधानः, किन्तु अस्मिन् काले सः अप्रधानः इति तादृशरूपेण। अन्यत्र एतत् उदाहरणम् अन्यत् वर्तते। यदा शीतकाले एतत् काले एव श्रीरामः प्रस्रवणगिरौ आसीत्। सीतावियोगाग्निना युक्तः श्रीरामः प्रस्रवणपर्वते रात्रौ शैत्यबाधा अधिकं वर्तते, अतः तत्र उपविष्टवान्। सीतां चिन्तनं कुर्वन्, सीतायाः चिन्तनं कुर्वन्
अरे कि कुत्र गता मम पत्नी केन नीता कुत्र वर्तते न जानीमः इति वियोग संतप्तः यदा सः तत्र उपविष्टः सर्वे कपयः आगत्य अराउंड टू श्रीराम एन्सर्कलिंग all are sat down श्रीरामस्य सर्वतः कपयः सर्वे उपविष्टाः सुखतया किमर्थमिति चेत् शैत्यबाधा वर्तते किंतु श्रीरामे वियोगाग्निः वर्तते अग्नेः तापः आगतः उष्णम् आगतम् अतः शैत्येपि शीतबाधा विरहिताः कपयः सर्वे सुखेन सन्तः अग्निः श्रीरामस्य हृदये वियोगाग्निः वर्तते अग्नेः उष्णता आगमिष्यति इति रामस्य परितः सर्वे कपयः सर्वे उपविष्टाः तेषां शैत्यबाधा किमपि नास्ति किमर्थमिति चेत् अग्निः वर्तते कदा ఎంత చలి ఉన్నా అగ్ని చుట్టూ అగ్ని పక్కన కూర్చున్నామనుకో ఆ బాధ మనకు తెలియదు చలి ఏమిటిదో తెలియదు తథైవ కపయः సర్వేపి శైత్యబాధయా నివృత్తాः సంజాతాः హాయిగా ఉన్నారు ఏతస్మిన్నంతరే హనుమాన్ ఆగత్య श्रीराम सीता मया दृष्टा इति उक्तवान् यदा सीता मया दृष्टा दृष्टा सीता इत्युक्तं तदा रामस्य वियोग अग्निः गतम् अग्निरेव गतम् यदा अग्निः गतः तदा शैत्यबाधा अधिकं सञ्जातम् अरे एतावत् पर्यन्तं वयं सर्वे comfortably enjoying the even heat of the fire virahagni of Ramachandra but Anjaneya you did a wrong when you informed automatically the fire is extinguished and Shaityabadha started giving trouble to us iti kapayah sarve kupyanti pavanatanayaya all monkeys are scolding the Hanuman why you have come unnecessarily informed the message of Sita to Sri Rama then automatically that fire is extinguished शैत्यबाधा दायक संजातः इति उपरि नाम कपयः कुप्यन्ति वा सीता वृत्तान्तं श्रुत्वा कपयोपि सन्तोषम् अनुभवन्ति किन्तु अत्र वाच्यार्थस्य प्राधान्यं व्यङ्ग्यार्थस्य अप्राधान्यम् इति उदाहरणं दत्तं तृतीयं भवति अव्यङ्ग्यं तत्र ध्वनिरेव न भवति केवलं शब्दचमत्कृतिः अर्थचमत्कृतिः playing with the words, playing with the meaning. Gimmicks only. There is gimmicks, that's all. Nothing is there. Only gimmicks. Kukatoka, kutoka, toka, kukka, kutoka. Evameva, repetition of the words. Tatra kimapi nabhavati. Kintu playing with the words. Sabhangaslesha, abhangaslesha, yamakam. Bahu bahu prayasani krutta. तत्र शब्दानाम् आवृत्तिं कृत्वा लयात्मकतां नयन्ति तदेव इदानीन्तनकाले कविता नाम तदेव कविता इदानीन्तनकाले who is playing with the words repeatedly using the words that is कविता तत्र किमपि न भवति अर्थः नास्ति ध्वनिः नास्ति किमपि तस्य उदाहरणमपि दत्तं विनिर्गतं मानदमात्ममन्दिरात् इति उदाहरणं यदा हयग्रीव राक्षसः अगतः तदा हयग्रीवः भगवतः अवतारः वर्तते कदा आधारं सर्वविद्यानां हयग्रीवम् उपास्महे हयग्रीवः एकः राक्षसः आसीत् तेन वरं किं प्राप्तं नाम केवलं मम नामधारिणा एव अहं मारितव्यः तस्यापि नाम हयग्रीवः भवेत् विष्णुरेव यदा प्रलय काले वेदान्
सोमकासुरः वेदान् चोरयित्वा वेदहीनं कृतं। तदा विष्णुः तेन सह युद्धं कृत्वा वेदान् रक्षितवान्। युद्धं बहु कष्टयुक्तं युद्धम् आसीत् सोमकासुरेण साकं। तदा श्रान्तः महाविष्णुः निद्रां प्राप्तवान्। निद्रां नाम गाढनिद्रां मासाः सञ्जाताः, संवत्सराः सञ्जाताः, निद्रातः उपरि नागमिष्यति एव महाविष्णुः। तदा किं कर्तव्यम्? यदि महाविष्णुः न भवति चेत् लोकस्य रक्षा एव न भवति। राक्षसाः सर्वे शीघ्रमेव आगमिष्यन्ति। अतः सर्वे देवाः अपि एकत्र आगत्य एकं कीटकं निर्माय तं कीटकम् उक्तवन्तः, हे कीटकः, त्वं गत्वा तत्र महाविष्णवे निद्राभङ्गं क्रियताम्, येन सः निद्राभङ्गं प्राप्य तव ध्वनिं श्रुत्वा निद्राभङ्गं प्राप्य उत्थितो भवति, लोकरक्षा भवति इति कीटकं ते उक्तवन्तः। तत्र महाविष्णुः सोमकासुरेण युद्धं कृत्वा बहु श्रान्तः। तत्र पिल्लो अपि नास्ति, किमपि नास्ति। तदेव धनुः तत्र शिरः अधस्तात् संस्थाप्य टाइड विथ द रोप जायुक्तं धनुः एव शय्या पिल्लो रूपेण स्थापयित्वा सः निद्रां प्राप्तवान्। एष कीटकः तत्र गत्वा प्रयत्नम् अकरोत्, किन्तु न उत्थापितः। तदा स कीटकः धनुषः तत्र वर्तते किल स्ट्रिंग्स्, तस्य दंशनं कर्तुम् आरब्धं कृतवान्। दारं धनुस्సు యొక్క కట్టినటువంటి అల్లెత్రాడు यदा दंशत् सञ्जातः एकवारमेव धनुः विस्तारितः सञ्जातः, तेन विष्णोः शिरः अपि शिरोहीनः विष्णुः सञ्जातः। अरे हे कीटक, अस्माभिः किमुक्तं केवलं निद्राभङ्गं कुरु इति, त्वं तु तत्र गत्वा तस्य शिरः एव आहरत्रे, शिरच्छेदं कृतवान्। किं कर्तव्यम् इदानीं? विष्णोः शिरः एव नास्ति। तदा ऋषिभिः सर्वैः उक्तं, तत्र अश्वः वर्तते, अश्वस्य शिरः एतस्य स्थाप्यते चेत् पुनः उत्थितो भवति इति हयग्रीवः सञ्जातः। स एव हयग्रीवः हयग्रीव राक्षसं महानत्। किमर्थमिति चेत् हयग्रीव राक्षसस्य वरः केवलं मम नामधारिणा एव मम मरणं भवेत् इति तत्र पुराणेषु लिखितं वर्तते। तादृश हयग्रीव राक्षसः यदा आगतः अमरावती नाम देवानाम्, एषा अमरावती नास्ति, एषा विजयवाड़ा गुंटूर् मध्ये एषा अमरावती न, सा अमरावती देवानां नगरी राजधानी। सर्वेपि भीताः सञ्जाताः। हयग्रीवः तादृशः डेमन् राक्षसः। कवाटान् सर्वान् अपि बन्धनं कृतवन्तः। कवाटबन्धनं यदा वर्तते इति चेत् यदा भयेन अक्षिन्मेलनं क्रियते चेत् कल्लु मूसुकपोवडं, तदा द्वारबन्धनं कृतमिति तत्र वर्णितं वर्तते। तत्र केवलं वाच्य चमत्कृतिः वर्तते, किमपि तत्र नास्ति, ध्वनिः नास्ति। अतः एतत् अधमं काव्यम् अर्थचित्रमिति कथ्यते। शब्दचित्रस्य तु प्लेयिंग विथ द वर्ड्स, तत्र अर्थः किमपि न भवति। इदानीम् अस्माकं सुप्रभाते वर्तते, ननाथो ननाथः, सदा वेंकटेशं स्मरामि स्मरामि, हरे वेंकटेश प्रसीद प्रसीद, प्रियं वेंकटेश नाम तत्र एकैकस्य पदस्य आवृत्तिः वर्तते।
विना वेंकटेशम ननादो ननाद तत्र अर्थमेव नास्ति प्रथमपदस्यैव तथा तदैव अर्थः द्वितीयपदस्य सच नाम यदि पदस्य अन्यः अर्थः भवति चेत् तत् चमत्कारं भवति अनेकदन्तम् एकदन्तं तत्र चमत्कारः वर्तते कथयामि तत्र चमत्कारः वर्तते अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे अगजानन गजानन तत्र चमत्कृतिः वर्तते विना वेंकटेशं ननादो ननाद उच्यतां कः चमत्कृतिः यदि नादशब्दस्य प्रथमम् एकः अर्थः द्वितीयनादशब्दस्य अन्यः अर्थः भवति चेत् तद् अङ्गीकुर्मः किन्तु तत्र अर्थः एव नास्ति विना वेंकटेशं ननादो ननादः सदा वेंकटेशं स्मरामि स्मरामि हरे वेंकटेश प्रसीद प्रसीद प्रियं वेंकटेश नाम तत्र शब्दचमत्कृतिः प्लेयिंग विथ द वर्ड्स मेकिंग द जिमिक्स एतादृशं शब्दचित्रम् अधमं काव्यं भवति इति तत्र काव्यभेदाः निरूपिताः that only I am saying repetition of the word for rhythmic tadeva for rhythmic purpose they are using rhythmic purpose rhythm tatra comes but there is no attractive meaning example agajanana gajanana anekadanta ekadanta there is a beautiful meaning is there okay we will accept तत्र अन्यः अर्थः एव नास्ति just repetition of that is called shabda chamatkriti playing with the words means to bring the rhythm emphasizing on that one okay anyhow this is adhama kavyam only this is not first or second it is third category only next प्रथमम् उक्तं शब्दार्थौ काव्यमिति शब्दः कतिविधः अर्थः कतिविधः तद् ज्ञातव्यं किल कालिदासोऽपि कथयति वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति वाक् अर्थः शब्दः अर्थः सरस्वती शब्दार्थ स्वरूपः शब्दः कतिविधः अर्थः कतिविधः तदपि ज्ञातव्यं किल शब्दः त्रिविधः वाचक शब्दः लाक्षणिक शब्दः व्यंजक शब्दः वाचक शब्दः नाम यदा गच्छ गच्छ नाम गमनं कुरु इति अर्थः गच्छ इति वाचकं तस्य गमनं कुरु इति अर्थः इति वाचक शब्दः भवति यदि प्रेम्णा उच्यते चेत् गच्छ इति चेत् यदि प्रेम्णा नायिका प्रियं प्रति कथयति यदि नो चेत् इदानीं देवः अत्र आगतः गच्छ इति कथ्यते चेत् गमनं कुरु इति अर्थः एव मा गच्छ इति अर्थः भवति यदि अस्माकम् अत्यन्त निकटः आगमिष्यन्ति चेत् गच्छ तव इष्टं यदि त्वमपि एवं क्रियते चेत् वयमपि तदेव कुर्मः नाम गच्छ इत्यर्थस्य मा गच्छ अद्य मा गच्छ अद्य स्थीयतां बहु कालात् अनन्तरं इति प्रेम्णा उच्यते चेत् तथैव सर्वेपि गच्छन्तः किं कथयन्ति इन् मराठी आल्सो यतो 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 अन्टे किमिति आगच्छामः इति किन्तु किं कुर्वन्ति तत्र गमनं कुर्वन्ति आगच्छन्ति इति आगमनं कथयन्ति किन्तु तत्तु गमनाय वस्तामंडी इन तेलुगु आल्सो वस्ताम मीन्स आगमनं वा गमनं वा किम अर्थः कः वस्तावंटे कमिंग आर गोइंग व्हाट इज द मीनिंग वस्तावंटे అంటే व्हाट इज द मीनिंग यू टेल मी नौ प्रेजेंट वर्तमान काले किं क्रियते तेन उच्यते वस्तावंडी
ప్రాక్టీస్ మధ్య గమనం తదేవ కిల. అదే వెళ్లే ముందు ఎవరు కూడా వెళ్తామండి అన్నాడు. ఇంకొకటి కూడా చెప్తున్నాను, యస్యాం కస్యాం అపి భాషాయాం వెళ్తామండి అంటే అర్థం అది అమంగళం అవుతుంది. అది అనకూడదు కదా, యుఫెమిజం. యుఫెమిజం అని, ఎందుకంటే అమంగళమైన పదాలని మనం ఎన్నడూ వాడకూడదు. No, when we are leaving, why can't you say వెళ్తామండి? Why can't you say when you are doing the same work? Why can't you say సత్యం? ఏదో ఒకటి. ఇది ఇది ద్వితీయం లాక్షణిక శబ్దం. వస్తామండి అనేది లాక్షణిక శబ్దం, కానీ అర్థం వేరు. లక్ష్యార్థం ఈజ్ డిఫరెంట్. అనదర్ ఈజ్ వ్యంజక శబ్దం, అర్థం ఈజ్ వ్యంగ్యార్థం. సంజ్ఞాలోకంలోనైతే మస్తు ఇక దానికి ఉదాహరణలు ఇస్తాడు. ఒకటంటే ఇంకో విపరీతమైన అర్థమే వస్తుంది. భ్రమ అంటే మా భ్రమ, గచ్చ అంటే ఆ గచ్చ. ఇక ఇది వ్యంజక శబ్దం. అక్కడ శబ్దమేమో వ్యంజకం, అర్థమేమో వ్యంగ్యం. ఇది త్రివిధ శబ్ద త్రివిధ అర్థ. సాద్వాచకో లాక్షణిక శబ్దోత్తర వ్యంజక స్త్రిధ. వాచక శబ్ద లాక్షణిక శబ్ద వ్యంజక శబ్ద. తథైవ అర్థాః అపి త్రయః వాచ్యార్థః వాచక శబ్దేన గచ్చతే, లక్ష్యార్థః లాక్షణిక శబ్దేన గచ్చతే, వ్యంగ్యార్థః వ్యంజక శబ్దేన గచ్చతే. తత్ర శక్తయః అపి త్రయః అభిధ లక్షణ వ్యంజన. నామ ప్రథమం కిం వక్తవ్యం? వాచకः వాచ్యార్థः అభిధ इति एतत् एका पंक्ति. द्वितीयं लाक्षणिक शब्दः लक्ष्यार्थः लक्षणा वृत्तिः इति द्वितीयं. तृतीयं भवति व्यंजक शब्दः व्यंग्यार्थः व्यंजना शक्तिः इति. शब्दानां त्रिप्रकारत्वं, अर्थानामपि त्रिविधत्वं, शक्तीनामपि त्रिविधत्वं तत्र वर्तते इति तेन तत्र प्रथममुक्तम्. अर्थः त्रिविधः, शब्दः त्रिविधः, शक्तिरपि शक्तयः अपि त्रिविधाः इति तत्र उक्तम्. एतादृशानां पदानां समूहः एव वाक्यं भवति. अक्षराणां समूहः किं भवति? पदं भवति. पदानां समूहः वाक्यं भवति. अक्षराणां समूहः पदम्. We have the organic language and inorganic languages. Like in chemistry, we have the organic language as well as inorganic language. नाम यस्यां भाषायाम् अक्षराणां समुदायेन पदं भवति, दे आर ऑर्गेनिक लैंग्वेजेस. सर्व अस्माकं भारतीय भाषाः. किन्तु इनॉर्गेनिक भाषाः अपि सन्ति. तत्र पदं नाम अक्षराणां समूहः न. पदं नाम एकमेव अक्षरं. चैनीस्, चैना भाषायाम् अस्माकं इंडिया INDIA इति अक्षराणां समूहेन आङ्ग्लभाषायां, किन्तु चैना भाषायां तथा नास्ति. इंडिया नाम एकमेव अक्षरं, चैना एकमेव अक्षरं. किमर्थं वा? तत्र एकं पदं नाम एकमेव अक्षरं. कोरियन् लैंग्वेज आल्सो काचन भाषाः सन्ति. एतद् आश्चर्यकरं वर्तते. पदानां समूहः आर्गानिक लैंग्वेज मध्ये, इनॉर्गानिक लैंग्वेज मध्ये पदानां समूह अक्षराणां समूहः नास्ति. एकैकम् अक्षरम् एकैकं पदम्. एषा अपि भाषा सरस्वत्याः चमत्कारः. तादृशाः अपि भाषाः सन्ति. चैना भाषायां तदेव वर्तते. इनॉर्गानिक लैंग्वेज, कोरियन लैंग्वेज, तत्र
टिबेट् वा जपानीस् आल्सो काश्चन भाषाः सन्ति पदं नाम एकमक्षरम् एकं पदं नाम एकमक्षरम् किन्तु अस्माकं भाषासु अक्षराणां समूहः पदं वर्तते न तत् केचन नाम रा नाम रम्मु इति अक्षरद्वयं किन्तु अंडर्स्टाण्ड् पो नाम पोम्मु इति अक्षरद्वयमेव किन्तु शार्ट्कट् रीत्या एकेन अक्षरेण वयम् अतः उच्यते किन्तु अस्माकम् अभिप्रेतः अर्थः रम्मु पोम्मु एकाक्षर पदानि एव न सन्ति किन्तु अस्माकम् उपयोगाय किमर्थं बहु अक्षर उच्चारणम् एकेनैव अक्षरेणैव अर्थज्ञानं भवति चेत् इति शार्ट्कट् मेथड् किन्तु चैना कोरिया जापानीस् लैंग्वेज मध्ये तदा नास्ति एकं पदं नाम ओन्ली एकम् अक्षरम् तादृशाः अपि भाषाः सन्ति इनॉर्गेनिक लैंग्वेजेस ओके प्रायशः 99% of the languages are organic language only either you take English or Hindi or you take any Indian language these all are अक्षराणां समूहेन पदं भवति पदानां समूहेन वाक्यं भवति केवलं पदानां समूहः न तेषां तानि पदानि आकांक्षा योग्यता आसक्तिः आकांक्षा भवेत् केवलं रामः कृष्णः गोविन्दः इति पदं भवति वा वाक्यं भवति वा रामः कृष्णः सीता लक्ष्मण तद् वाक्यं भवति वा नो चेत् गच्छति व्रजति जम्पति इति तदपि वाक्यं न भवति किल योग्यता भवेत् पदयोः अथवा पदानां मध्ये एकैक अन्वयाय योग्यता रामः गच्छति रामः स्वपिति इति पदमध्ये योग्यता योग्यता तथैव योग्यता भवेत् किमुक्तं त्रयः तत्र अपेक्षिताः आसक्तिः योग्यता सन्निधिः इति त्रयः नाम रामः उच्यते चेत् तदनन्तरं वक्तव्यं वनं गच्छति अयोध्यां इति तदनन्तरमेव तस्मिन् काले एव वक्तव्यम् अद्य रामः इति उक्त्वा सः दण्डकारण्यम् इति गच्छति चेत् अन्वयः न भवति आसक्तिः आसक्तिः नाम शीघ्रं यथा शीघ्रं मध्ये व्यवधानं किमपि न भवेत् तदैव तादृशानां पदानां समूहः वाक्यार्थः भवति इति तत्र वाक्यस्वरूपं निरूपितं तस्य उदाहरणमपि तत्र वाच्यार्थस्य उदाहरणं दत्तं लक्ष्यार्थस्य उदाहरणं दत्तं व्यङ्ग्यार्थस्यापि उदाहरणं दत्तं तत्र अर्थः त्रिविधः उक्तं किल वाच्यार्थः लक्ष्यार्थः व्यङ्ग्यार्थः एकैकस्य अर्थस्य उदाहरणं तत्र दत्तं वर्तते तदनन्तरं किमर्थं पदानि प्रयुज्यन्ते प्रयोजनं भवति किल अर्थक्रियाकारित्वं पदानां पदोच्चारणस्य प्रयोजनं किमपि अस्माभिः पदम् उच्यते वाक्यम् उच्यते तेन वाक्यं श्रुत्वा अन्यः किमपि क्रियां कुर्वन्ति अहं कथयामि उत्तिष्ठ उत्तिष्ठ नाम मम वाक्यं श्रुत्वा तावत्पर्यन्तम् आसने उपविष्टः उत्थानं करोति तदैव मम पदस्य वाक्यस्य प्रयोगः अर्थक्रियाकारित्वं पदस्य वाक्यस्य प्रयोगः तत्र पदः किं बोधयति इति चेत् तत्र तत् शास्त्रविषयः वर्तते तत्तेन निरूपितं वर्तते जाति व्यक्ति गुण क्रिया इति कानिचन पदानि जातिबोधकानि व्यक्तिबोधकानि क्रियाबोधकानि इति तत्र निरूपितं वर्तते तदनन्तरम् अभिधा लक्षण व्यञ्जन
शक्तिः इति वर्तते। अभिधा शक्तिः, लक्षणा शक्तिः, व्यञ्जना शक्तिः। अभिधा शक्तिः नाम त्वया यत् पदमुच्यते तस्य अर्थः ज्ञाप्यते चेत् तत् वाच्यार्थः भवति। मुख्यार्थः तदपि मुख्यार्थः। मुख्यार्थः नाम मुखमिव, यदा मनुष्यदर्शनेन प्रथमं मुखमेव दृश्यते किल, तथा शब्दश्रवण अनन्तरमेव यत् प्रथमम् अस्माकं मस्तिष्के आगमिष्यति। ఇప్పుడు ఘటః అన్నాడు అనగానే ఇన్ అవర్ బ్రెయిన్ కదా ఏ షేప్ కమ్స్, ఘటాకారం, అది మనలో ఫ్లాష్ వచ్చేస్తుంది ఇమ్మీడియట్లీ. కౌహు అనగానే మనకు ఒక 4 కాళ్లతో ఉన్నటువంటి, తోకతో ఉన్నటువంటి ఒక జంతువు అనేది మన మేధస్సులో ఫ్లాష్ వచ్చేస్తుంది. అది దాని యొక్క అర్థం. అది ఇది ముఖమివ, మనిషి అనగానే కనిపించేది ముఖమే, చేతులు కాళ్ళు ఇవన్నీ తర్వాత. ముఖమివ ముఖ్యార్థః, దట్ ఈస్ ద ప్రామినెంట్ మీనింగ్, దట్ ఈస్ ద ప్రైమ్ మీనింగ్, దట్ ఈస్ ద ఫస్ట్ మీనింగ్. శబ్దం వినగానే మన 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 బ్రెయిన్లో దాని యొక్క ఆకారం అనేది వచ్చేస్తుంది. వాటర్ అనగానే వాటర్ కనిపిస్తుంది అక్కడ. టీ అనగానే టీ బ్రెయిన్లో కనిపిస్తుంది. మీల్స్ అనగానే వచ్చేస్తుంది మీల్స్. అదంతా అక్కడ అంటే ఒక శబ్దం వినగానే కదా ఇమ్మీడియట్లీ వి విల్ గెట్ దట్ పిక్చర్ ఇన్ అవర్ బ్రెయిన్, దట్ ఈస్ కాల్డ్ ముఖ్యార్థ. ఎక్కడ sometimes we feel that one, this mukhyartha is not convincing, not coherent actually. For example, town in the Ganges, Ganga river, town in the Ganga river. How it is possible? Ganga means bahati pani. प्रवाहे नगरं भवति वा, भवनानि भवन्ति वा, भवनेषु जनाः वसन्ति वा? अतः गंगायां घोषः इति उच्यते चेत् नाम anybody wants to know about that one, where is the Vishwanatha temple? गंगायामेव विश्वनाथ मन्दिरं वर्तते इति कथ्यते. गंगायां विश्वनाथ मन्दिरं भवति वा? गंगा तटे, गंगाम अनुसृत्य, very close. You should not go to, because tatam means this is far away from here also, that is also tatam, this is atah tai gangayam iti kachyate. Poet can use Ganga tate gosha, Ganga tate Vishwanatha devalaya, he cannot say that one, but he wants to say that one. Ganga is as much pious, Vishwanatha temple also that much pious. Ganga is as much cool, the temple also same. Shaityam pavanatvam, and purposefully he wants to use that one Gangayam Ghosha. అంతేగాని గంగా తీరే ఘోష అని చెప్పడం కాదు. He can use, but purposefully he was using. So Gangayam means not in the water, Ganga tate iti artha. अत्र तटे इति अर्थः केन भवति, अभिधा न भवति, मुख्यार्थः न भवति. अतः एतत् लाक्षणिक प्रयोगः, शब्दः लाक्षणिकः, लक्ष्यार्थः लक्षणाशक्त्या बोध्यते. मुख्यार्थबाधे लक्षण, यदा मुख्यार्थस्य वाच्यार्थस्य बाधा भवति तदा लक्ष्यार्थः स्वीक्रियते. రోడ్డు మీద మా ఇల్లు, రోడ్డు మీద ఉంటుంది ఆ ఇల్లు, చెప్పండి ఎప్పుడైనా. ఆన్ ద రోడ్ మై హౌస్, ఆన్ ద రోడ్ ఇస్ మై హౌస్, జనరల్లీ వి విల్ యూజ్. భవతి వా రచ్చాయాం గృహం భవతి వా? టచింగ్ ద రోడ్, purposefully he wants to say you need not search for my house, and you just come to that area, automatically you will recognize. इति लाक्षणिक प्रयोगः भवति. अन्यः, how is he means, he is a tiger, we will say.
ఈజ్ ఏ టైగర్ भवति वा? मनुष्यः सिंहो भवति वा? तस्य 4 पादाः सन्ति वा? पृष्ठं वर्तते वा? सः सिंहः भवति वा? किन्तु अस्माभिः उच्यते ఈజ్ లైక్ ఏ టెర్రర్ ఈజ్ ఏ టైगर् इति कथ्यते, प्रयोगः क्रियते। तत्र लक्ष्यात् टैगर् नाम यदा सिंहः पराक्रमं वर्तते, निर्भयत्वं वर्तते, तस्य भयं कदापि न भवति। सिंहस्य सर्वेषां भयं ददाति, किन्तु निर्भयं वर्तते, साहसं वर्तते, धैर्यं वर्तते। अतः तादृशगुणाः पुरुषे सन्ति इति सिंहो माणवकः इति कथ्यते, अग्निर्माणवकः इति कथ्यते इति। नाम मुख्यार्थबाधे तत्र लक्ष्यार्थः भवति। मुख्यार्थबाधे तज्जोगे रूढितोद प्रयोजनात् अन्योर्थो लक्ष्यते यत् सा लक्षण आरोपिता क्रिया। यत्र मुख्यार्थबाधः भवति तदा रूढितः अथवा प्रयोजनतोऽपि वा मुख्यार्थयुक्तः अन्यः अर्थः यत्र भोज्यते सा लक्षणा भवति। Where there is the primary meaning, the first meaning is not conveying any sense, so automatically we will switch over to the secondary meaning, that is implicative meaning, implied meaning. First is expressive meaning, second is implied meaning, and third is suggestive meaning. Dhvani means suggestion, implication means lakshyartha, expressive meaning means pachyartha. So यत्र मुख्यार्थस्य बाधा भवति तदा मुख्यार्थ संबंधी अन्यः अर्थः, मुख्यार्थ संबंधी एव, तत्र रूढेः अथवा प्रयोजनं। रूढिः कुत्र भवति? कुत्रचन प्रयोजनं भवति। तत्र रूढेः उदाहरणं किं वर्तते? कर्मणि कुशलः, is expert in the work, is an expert, is a skillful person. Kushalaha, original meaning is kusha means darbha, sacred grass. Laha means cutter. One who cuts the sacred grass is called kushala. Means he is cutting the darbha, sacred grass now. అంతేనా? కుశల అంటే అదర్థమా? కర్మణి కుశల మీన్స్ స్కిల్ఫుల్ పర్సన్ అని అర్థం, కానీ నాట్ కటర్ ఆఫ్ ద సాక్రెడ్ గ్రాస్. అట్లే ప్రవీణ అని ఉంటుంది. ప్రవీణ ఒరిజినల్ మీనింగ్ ఈజ్ ప్లేయర్ ఇన్ ద వీణావాదన. ఈజ్ ఎ ప్రవీణ మీన్స్ ఈజ్ ఎ వీణావాదన, ఈజ్ ఎ మ్యూజిషియన్. హ్యాస్ హి కమ్, we will say that he is a very clever sir, is a pravina, we will say. Pravina means whether he is a veena player. No. Because in the playing of the veena also skills are required. Otherwise those strings will cut your fingers. So he is expert doing skillfully. Yada veena vadane naipunyam apekshate तादृश नैपुण्यवान पुरुषः इति कथ्यते. तदैव ग्रेजुएट is called in all the Indian language snataka. Original meaning is snataka means who has taken the snanam, who has completed the bathing. స్నానం చేసిన వాడు స్నాతకుడు. అంటే వీడు ఇన్ని రోజులు స్నానం చేయలేదు, ఇప్పుడు స్నానం చేస్తున్నాడనా? వాట్ ఈస్ ద మీనింగ్ ఆఫ్ స్నాతక? అంతేగాని స్నానం చేస్తున్నాడని కాదు కదా అక్కడ. స్నాతక ఇవన్నీ ఏంటంటే రూఢి అని అంటాం మనం. ఇప్పుడు పంకజం అని ఉంది. పంకజం అంటే పంకం అంటే బురద,
కదా, మడ్. జా మీన్స్ బార్న్ ఇన్ మడ్. దాంట్లో నత్తు వస్తుంది, నాచగుళ్ళు వస్తుంది, గడ్డి వస్తుంది, అన్ని పుడతాయి బురదలోనే, పురుగులు ఉంటాయి. మరి అవన్నింటినీ పంకజాలు అంటామా? We never use kada. We will use for exclusively for only lotus. Why means Rudi? We are technically, we are applying this word to only for lotus. అంతే కదా. ఇప్పుడు ఇంట్లో రామయ్య, వీధిలో కృష్ణయ్య అన్నామనుకో, ఇక అంటే అతని ఇంట్లో ఈజే శ్రీరామ, అవుట్ సైడ్ ఈ శ్రీకృష్ణ అని అర్థమా? కాదు కదా, కాదు కదా. ఇక్కడ రాముడు కృష్ణుడు ఆ పదాలతో ఇక్కడ అర్థమే లేదు. వీఆర్ యూజింగ్ ఇన్ అనదర్ మీనింగ్ కదా. అతనండి ఇప్పటికీ నిత్యాగ్నిహోత్రి అంటాం. నిత్యాగ్నిహోత్రి మీన్స్ యూ టెల్ మీ, నిత్యాగ్నిహోత్రి అంటే పవిత్రుడు, అగ్ని వర్షం చేసేవాడు అని అర్థమా? No, Rama means here is character. Krishna means Dila character. That's all. To meaning. That is different. No, there the meaning is. Ammo, Hare Rama, that is it. The Shodashaka, 16 names of. We are inviting actually God, invoking the God. That was. Invoking the deity with the 16, sweet 16. Shodashakam Nama, that one. That is more important. Okay, not that one. So, Vivaha, in the marriage also, means Snatakam is whether he is taking bath. No. Snatakam is completed. Technically we are using. These all are technical words, Rudi words. Is a Dharmaraj and antam. Dharmaraj ante always అర్థంలో నాట్ దట్ వన్ ఈజ్ ద ఫాలోయర్ ఆఫ్ ధర్మ అని చెప్పడం కాదు. ధర్మరాజా ఈజ్ ఎ గ్రేట్ పర్సన్, ఈజ్ ద సన్ ఆఫ్ ద ధర్మ. విదుర అండ్ ధర్మరాజా ఇన్ మహాభారత బోత్ ఆర్ ద సేమ్ అంశాస్, సన్స్ ఆఫ్ ద ధర్మ. ఇద్దరు కూడా యూ కెన్ రీడ్ ఇన్ ద మహాభారత. when Gandhari, Kunti, Dhritarashtra go for Vanaprasthashram, that is also on the advice of Vidura only. And Vidura also goes along with them. But wherever this trio, they are performing Vanaprasthashram on the bank of Ganga. Vidura is very near. On the bank of Yamuna, he was doing Vanaprasthashram. And afterwards, these Pandavas will go there. They want to see, because some days ago, by that time only Vidura, religious is pranam, and automatically his soul comes and immenses in the Dharmaraja. ఇది ఉంది మహాభారతంలో ఉంది నేను చెప్పడం. విదురుడు ప్రాణాలు శిశుపాలుడు దంతభక్తుని ప్రాణాలు వచ్చేమో పరమాత్మ కృష్ణుడిలో కలిశాయి. మీరు చూడండి, మహాభారతంలో ఉంది, నేను చెప్పడం కాదు, వేదవ్యాసుడు చెప్పాడు. శిశుపాలుణ్ణి ఎప్పుడైతే 100 తప్పులు చేశాడో సుదర్శన చక్రంతో చేయగానే అందరూ చూస్తూ ఉంటే అతని జ్యోతి ఆత్మ వచ్చి శ్రీకృష్ణుల్లో కలుస్తుంది. ఇక్కడ విదురుని యొక్క ఆత్మ అందరూ చూస్తూ ఉంటారు, అది వచ్చి ధర్మరాజులో కలుస్తుంది. చాలా పవిత్రుడు విదురుడు. లో ప్రొఫైల్, ఎప్పుడు కూడా కఠినంగా మాట్లాడలేదు. అహంకారం అనేది ఒక్క రవ్వంత కూడా లేదు అతనిలో. ఎప్పుడు కూడా చాలా చాలా లో ప్రొఫైల్. యాక్చువల్గా చెప్పాలంటే ఇప్పుడు పాండురాజు నాట్ క్వాలిఫైడ్, ధృతరాష్ట్ర బ్లైండ్, హీ కెనాట్ రూల్. ఇద్దరు డిస్క్వాలిఫై అయిపోతే మూడో వాడు ఎవరు అంటే he has to climb for the kingship. Actually he is the right person. కానీ నాకు వద్దు అని చెప్పేస్తాడు. I am born in a Shudra caste, I am not eligible to rule అని అంత ఓపెన్ గా చెప్పేవాడు.
ఇంకెవరు చెప్పరు. అతని గొప్పతనం ఏంటంటే అతను ఒకటే పెట్టుకున్నాడు టార్గెట్. ఆ మాండవ్య ఋషి నాకు శాపం పెట్టాడు, ఇక్కడికి వచ్చాను, ఎంత తొందరగా మళ్ళీ అటు వెళ్ళిపోతాం. దట్స్ ఆల్. ఇది టార్గెట్ ఈజ్ ఓన్లీ మాండవ్య ఋషి శాపంతోనే నేను ఇక్కడ వచ్చి పడ్డాను, ఈ శరీరాన్ని వదిలిపోవాలి అని అది ఒక్కటే పెట్టుకున్నాడు. ఒకనాడు యాక్చువల్గా ఈ ధృతరాష్ట్రుడు ఉండి విదురుణ్ణి పిలిచి, విదుర, నీకంటే గొప్పవారు ఎవరు లేరా ఈ లోకంలో, నేను అందరినీ చూశాను, కాస్త నాకు అద్వైతం వేదాంతం చెప్పరా, వేదాంతం చెప్పి నాకు కొంచెం ఏదైనా జ్ఞానం కలిగేటట్టు చేయి, ఈ పుత్ర వ్యామోహంలో. వీడు కూడా ఏడుస్తాడు అన్నాడు. అంటే అప్పుడు విదురుడు ఏం చెప్తాడు తెలుసా, ఇంకొకళ్ళు ఎవరైనా అయితే ఇన్ దట్ ప్లేస్ ఆటోమేటికలీ హీ విల్ టేక్ ది వేదాంతం అండ్ టీచ్ కదా. టీచింగ్ టు ఏ కింగ్, ఇట్ ఈస్ అ గ్రేట్ ఆపర్చునిటీ. అందులో ఓన్ బ్రదర్ వాడు అడిగినప్పుడు కాదన్నాడు కదా, అంతేనా కాదా. కానీ విదురుడు అక్కడ మహాభారతంలో ఏమంటాడు తెలుసా, అన్నయ్య, అవుట్ ఆఫ్ అఫెక్షన్ యు ఆర్ ఆస్కింగ్, బట్ ఐ షుడ్ నాట్ టీచ్ వేదాంత, ఐఆమ్ ఏ శూద్ర అంటాడు. ఎంత అంత ఎవరేం చెప్తారో చెప్పండి. ఐఆమ్ బార్న్ ఇన్ ఏ శూద్ర ఉమెన్, ఐఆమ్ శూద్ర, ఐ హ్యావ్ నో పవర్ టు ప్రవచనం, ఓన్లీ అధ్యయనం, నాట్ అధ్యాపనం. అంతగా చెప్తాడు. నీకు కావాలంటే ఐ విల్ ఆస్క్ సనస్సు జాత, బ్రహ్మమానస పుత్ర, ఐ విల్ అప్రోచ్ ఫర్ ది సేక్ ఆఫ్ యూ అని సనస్సు జాతుడిని పిలిపించి మహాభారతంలో వేదాంతాన్ని చెప్పిస్తాడు ధృతరాష్ట్రుడు. అదే సనత్సు జాతీయం అని ఉన్నది. సనత్సు జాతుడు అంటే బ్రహ్మమానస పుత్రుడు. దేర్ ఏజ్ ఇస్ ఆల్వేస్ ఓన్లీ 5, దట్స్ ఆల్. నో డిక్రీజింగ్, నో ఇంక్రీజింగ్, ఆల్వేస్ లైక్ చిల్డ్రన్ టైప్ బ్రహ్మమానస పుత్ర. ఆ సనస్సు జాతుడు వచ్చి చెప్తాడు. ఆ సనస్సు జాతానికే మన శంకరాచార్యుల వారు భాష్యం రాశారు. భారతంలో 3ంటికి అతను భాష్యం రాసింది. ఒకటి ఏమిటి, ఒకటి ఎందుకంటే ఇదివరకే చెప్పాను, ప్రపంచంలోనే కవులకు జయంతులు ఉన్నాయి, మహాపురుషులకు జయంతులు ఉన్నాయి, కానీ ఏ పుస్తకానికి కూడా జయంతి లేదు. ఉందంటారా? ప్రపంచంలో ఇన్ ఆల్ ద లాంగ్వేజ్ ఐఎమ్ సేయింగ్, నాట్ ఇన్ సాంస్క్రిట్ ఆర్ ఇండియా, ఏ పుస్తకానికైనా జయంతి ఉందా? ఉందా? మీరు యూ సర్చ్ ఎవ్రీవేర్, ఓన్లీ భగవద్గీత హ్యాస్ జయంతి, దట్స్ ఆల్. అది దాని గొప్పతనం. అంటే దానిలో అంత చైతన్యం ఉంది. అది భగవద్గీతకు భాష్యం రాశాడు. సెకండ్ ఏమిటిది అంటే, శంకరాచార్యుల వారు భాష్యం రాసింది 3 మహాభారతం మొత్తంలో అంతా రాయలేదు ఆయన భాష్యం. ఆయన అనుకుంటే పెద్ద కష్టం కాదు, రాయొచ్చు, కానీ అవసరం లేదనుకుంటాడు. దీనిలో ఉన్నాయి 3 రత్నాలు ఉన్నాయి మహాభారతంలో, మిగతా అంతా ఆయన అక్కడికే డిసైడ్ చేసేసాడు. ఓన్లీ 3 ఆర్ జెమ్స్ ఇన్ ద మహాభారత. నెంబర్ 1 ఈజ్ గీత, నో డౌట్, అన్డౌటెడ్లీ. అందరూ రాశారు, మధ్వాచార్య రాశారు, రామానుజాచార్య, ఆల్ ఆర్ రిటర్న్. అది ప్రస్థాన త్రయంలో ఒకటి కదా. ఇక రెండవది విష్ణు సహస్రనామం, అది కూడా చాలా పవర్ఫుల్. దానికి భాష్యం రాశాడు శంకరాచార్యుల వారు. మూడవది సనస్సు జాతీయ, దీనికి శంకరాచార్యుల వారు భాష్యం రాశాడు. మిగతా వాటిని ఎక్కడా టచ్ చేయలేదు. 1,00,000 స్టాంజాస్, 18 పర్వాస్ అవన్నీ వదిలి పెట్టేశాడు. ఓన్లీ 3 has taken up because they are the 3 gems from the మహాభారత. విదురుడు ఎంత గొప్పవాడంటే ఎప్పుడూ లో ప్రొఫైల్. అందుకే కృష్ణుడు కూడా రాయభారానికి వచ్చినాడు అన్నాడు. రాయభారిగా he has come to the court in front of all the people. Whatever he wants to say, he has said that one. అయిన తర్వాత వేర్ he has to put up కదా, he is the great person. as a ambassador he is coming, so we should give the fitting, we have to provide that type of boarding and lodging with all the things we have to provide. He is already king of the Dwaraka, he is a great person, where we have to put up అని ధర్మరా వీళ్ళందరూ అనుకుంటాడు. దుర్యోధనుడు ఇల్లు కంటే
దుశ్శాసనుని భవనం బాగుంటుంది. మన రేవంత్ రెడ్డి కూడా అదే చూశాడు. బట్టి విక్రమార్క దట్ బిల్డింగ్ ఈజ్ మోర్ కదా కంఫర్టబుల్. అక్కడ అదే దుర్యోధనుని రాజ ఇల్లు కంటే ఇన్స్టెడ్ ఆఫ్ కింగ్స్ ప్యాలెస్ దుశ్శాసనస్ ప్యాలెస్ ఈజ్ బ్యూటిఫుల్, highly rich. So Duryodhana says, okay, we will arrange Sri Krishna's stay in the Dushasana's palace అంటాడు. అంటే కృష్ణుడు అంటాడు, I will go to my Vidura's home. No question of staying elsewhere. I will go to him. That's all. అంటే కృష్ణ himself prefers Vidura. That type of a great person is Vidura. He is a ఏదో పాపం శాపవశాత్తు వచ్చి ఇక్కడ పడ్డాడు, కానీ అతనికి ఉన్న జ్ఞానం ఎవరికీ లేదు. అది కూడా అది ప్రాక్టికల్ పర్సన్, ఈజ్ నాట్ ఎ ప్రీచింగ్ పర్సన్. ఈజ్ ఓన్లీ ప్రాక్టీసింగ్, దట్స్ ఆల్, నెవర్ ప్రీచెస్. అండ్ హీ నోస్ ఎవ్రీథింగ్. మహాభారతంలో అన్ని తెలిసిన వాళ్ళు ముగ్గురు. ఇద్దరేమో కరెక్ట్, ఒకటేమో కృష్ణుడు, బికాజ్ ఈజ్ ఎ గాడ్. అండ్ భీష్మ ఆల్సో సిమిలర్ టు కృష్ణ. కృష్ణునికి ఎంత జ్ఞానం ఉందో అంత భీష్ముడికి ఉంది, భీష్ముడికి ఎంత జ్ఞానం ఉందో అంత జ్ఞానం ఉంది విదురుడికి. వీళ్ళు ముగ్గురు, వీళ్ళకి అన్నీ తెలుసు, కానీ ఏమి తెలియనట్టు నటిస్తూ ఉంటారు. వీళ్ళు ముగ్గురు కూడా అంతే. ఇప్పుడు అతనికి తెలుసు కదా అంటే లక్క ఇంట్లో వాడు కాలబెడతాడని విదురుడికి ఎప్పుడూ తెలుసు. వాడు లక్క ఇల్లు కట్టక ముందే భవిష్యత్ అంతా విదురుడికి తెలుసు. వాడు ఎప్పుడైతే లక్క ఇల్లు కన్స్ట్రక్షన్ స్టార్ట్ చేసిండో ఈయన సొరంగం కూడా తయారు చేసిండు, సేమ్ ముహూర్తం. ఆయన ఎప్పుడైతే లక్క ఇల్లుకు ముహూర్తం పెట్టిండో భూమి పూజ, ఈయన సొరంగం కూడా మొదలు పెట్టేసిండు. అంటే విదురుడు అంత అంత తెలుసు, త్రికాలదర్శి. పోనీ అయిపోయిన తర్వాత అన్నాడు దుర్యోధనుడు ఎంత ప్రేమతో వచ్చి, మా అన్నలకు ఇప్పుడు మనమందరం కూడా శ్రాద్ధము తర్పణాలు ఇవ్వాలి, వాళ్ళకు మోక్షాన్ని పొందింపజేయాలి. ఎందుకంటే ఇప్పుడు అగ్నిలో దహించబడ్డారు కదా అని తర్పణాలకు పోదామని దుర్యోధనుడు ఎంతో ప్రేమ ఉన్నట్టు వీళ్ళ దగ్గరికి వస్తే పోదామంటే భీష్ముడు అంటాడు పోదామంటాడు. అంతే. భీష్ముడికి తెలుసు వాళ్ళు తావలేదు, విదురుడికి కూడా తెలుసు, ఎందుకంటే సొరంగం నుంచి వాళ్ళు ఎస్కేప్ అని. అయినా కూడా పోదామంటే పోదాం. భీష్ముడు పోయిండు, దుర్యోధనుడు పోతూ ఉంటే భీష్ముడు పోయిండు. వాళ్ళ తర్పణాలు చూస్తుంటే వాళ్ళో మంత్రం చదువుతుంటే వీళ్ళో మంత్రం. వాడు ముందర నటించాలి కదా, లేకపోతే అమ్మో అన్ని తెలుసని మళ్ళీ వాడు అంటాడు. అన్ని తెలిసినా కూడా తెలియకుండా ఉన్నది విదురుడు. దట్ టైప్ ఆఫ్ గ్రేట్ పర్సన్. ఓకే. కాబట్టి కుశల అంటే ఇవన్నీ కూడా టెక్నికల్ వర్డ్స్, అందు గురించి అక్కడ చెప్పినటువంటిది. ఇది మళ్ళీ రెండు రకాలుగా ఉంటుంది, రూఢి ప్లస్ ప్రయోజనం. ప్రయోజనానికేమో గంగాయాం ఘోష. Purposefully the poet is used. If you want to say, he can say Ganga Tate Ghosha, Ganga Tate Ghoshi, Kashi, Ganga Tate Vishwanatha Mandira. చెప్పొచ్చు కదా, అతను చెప్పదచ్చు. కానీ he wants to say Gangayam Vishwanatha Mandiram, emphasizing very close. అంటే Ganga as much pious, Vishwanatha temple also so much pious. Ganga is so cool and the temple also close. He wants to purposefully using. కాబట్టి లక్షణ రావాలి అంటే ఎయిదర్ ఒకటేమో రూఢి, ఒకటేమో ప్రయోజనం అక్కడ అని అది చెప్పాడు. దాని తర్వాత మళ్ళీ అది రెండు రకాలుగా అవుతుంది, ఉపాదాన లక్షణ, లక్షణ అని. ఇంకా కొంచెం ముందుకు పోయిన తర్వాత అది సారోపలక్షణ, సాధ్యవసాన లక్షణ అని ఈ విధంగా చెప్పుకుంటూ పోతాడు. ఇక్కడ ఒకటి మాత్రం క్వశ్చన్లో వచ్చేటువంటిది ఏంటంటే లక్షణ తేన షడ్విధ. అంటే నువ్వెట్లా చెప్తున్నావు అని అడగొచ్చు. విదురుడి లాగా నీకేమని తెలుస్తుందా అంటే పాత పేపర్లు అన్ని చూస్తే ఎక్కడ చూసినా కూడా అది కంపల్సరీ ఉంటుంది. అంతేగాని నాట్ ఫోర్కాస్టింగ్, ఐ డు నాట్ హ్యావ్ దట్ మచ్ ఎనీథింగ్. బట్ ఇన్ ద ఆల్ ద ఎగ్జామినేషన్ ఓల్డ్ పేపర్స్ లో చూస్తే ఇన్ ఎవ్రీ ఎగ్జామినేషన్ లక్షణ తేన షడ్విధ నిరూపయత అని ఉంటుంది. అప్పుడు అన్నిసార్లు ఉన్నది కాబట్టి వచ్చేసారి కూడా ఉంటుంది అని మనం ఊహించవచ్చుగా. అంతే కదా, మన లాజిక్. ఇప్పుడు నేను
మన ఇదేంటంటే నేను ఈ పండితుడిని చూశానంటే నేను చూశాను, నేను 100% చూశానా, వెనుక నుంచి చూశానా, సైడ్ నుంచి చూశానా, కింద నుంచి మిద్దంగా చూశానా, ఏం చూశాను? కొంచెం చూస్తాము, మిగతాది ఊహించుకుంటాం. తర్కములో ఏమిటి అంటే ప్రత్యక్షేణ దృష్టమపి అనుమానేన సాధయంతి. చూసేదేమో 10%, లాజికల్లీ గెస్సింగ్. ఇప్పుడు ఇట్లా చూసాం, ఇప్పుడు లైఫ్ సర్టిఫికెట్ ఇవ్వాలి అన్నారు. లైఫ్ సర్టిఫికెట్ ఇదివరకు ఏంటంటే పర్సనల్గా, ఇప్పుడు ఏంటంటే ఆన్లైన్ అయిపోయింది. అప్పుడు వాడు ఏమంటాడు అంటే బ్లింకింగ్ చేయమంటాడు, ఇట్లా కళ్ళు ఇట్లా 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 మినిమిట్లు కొడుతుంటారు. అది ఇండికేటర్ ఏంటంటే ఈ సర్వైవింగ్ అని. వీళ్ళకి బ్లింకింగ్ చేయవు కదా నువ్వు. లేకపోతే ఏంటంటే వీడు ఆర్టిఫిషియల్ ఫోటో తీసి అది కూడా లైఫ్ సర్టిఫికేట్ పెడితే ఎట్లా, డెడ్ బాడీని అనుకో పెట్టేసి తీసుకుందామని కూడా ఆలోచన చేస్తారు కదా. కాబట్టి వాడు ఏమంటాడంటే యు బ్లింక్ ద ఐస్ అంటాడు. బ్లింకింగ్ ద ఐస్ ఈజ్ ఓన్లీ ద హూ హ్యాస్ ద లైఫ్, దట్ పర్సన్ ఓన్లీ విల్ డూ అని. ఇవన్నీ కూడా ఉంటాయి. కాబట్టి లక్షణాధేన షడ్విధ ఇది కంపల్సరీ వస్తుంది. ఇట్లు అభిధ, లక్షణ, ఇక దాని తర్వాత ఇంకా వ్యంజన అనేటువంటిది కూడా ఉంటుంది. వాళ్ళు ఇక్కడికే మనం ఆపేస్తాం. వి విల్ గో ఫర్దర్ ఎనీ టైమ్, వి విల్ సీ. ఓకే, పునః సహనావతు సహనో భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. సర్వే భవంతు సుఖినః, సర్వే సంతు నిరామయాః, సర్వే భద్రాణి పశ్యంతు, మా కశ్చిత్ దుఃఖభాగ్ భవేత్. Yes, yeah.